एकविंशतिदशकं दशकं 21 नववर्षिणि सप्तद्वीपादयः च मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकम् अधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम् वर्षे प्रतीची ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येऽप्युदीची खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलम् अमत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनम् अधिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन् किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राघ्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिबन्हिरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिः उडुप्रकरैर्ग्रहैश्च पुच्छादिकेषु अवयवेषु अभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान्
गुरुगेहनाथ। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।